ഓം നമശിവായ ജീവിതത്തിൽ പ്രതിസന്ധികൾ വരുമ്പോഴും മനസ്സ് അശാന്തമാകുമ്പോഴും നമ്മൾ തേടുന്ന ഒരു അഭയസ്ഥാനമുണ്ട് അത് കൈലാസനാഥനായ ഭഗവാൻ പരമശിവന്റെ പാതാരിന്ദാണ് സർവചരാചരങ്ങളുടെയും രക്ഷകനായ ഭഗവാനോട് ഞാൻ അങ്ങേ അഭയം പ്രാപിക്കുന്നു എന്ന് അങ്ങേയറ്റത്തെ ഭക്തിയോടെ അപേക്ഷിക്കുന്ന ഒരു സ്തുതിയാണിത് ഭക്തിയുടെയും സമർപ്പണത്തിന്റെയും ഈ വരികൾ മനസ്സിന് നൽകുന്ന ശാന്തിയും ഊർജവും ചെറുതല്ല നിത്യവും രാവിലെയോ വൈകുന്നേരമോ ഇരുപത്തൊന്ന് തവണ ഈ മന്ത്രം ജപിക്കുക ശ്രീ ശിവായ നമസ്തുഭ്യം ഗൗരീപദേ സർവരക്ഷാകരാർത്ഥം മാം ആശ്രയാമി ജഗതീശ്വര ശ്രീ ശിവയ നമസ്തുഭ്യം नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वर श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वर श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वर श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्री शिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा शिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वर श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्री शिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा शिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वर श्रीशिवाय नमस्तुभ्यं नमस्तुभ्यं गौरीपते सर्वरक्षाकरार्थं माम् आश्रयामि जगदीश्वरा